शिवतमा शिवम् बभूव ते धनुः शिवाचरव्यायातभतया न रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी त्वया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुम् हेणयीमहे असंयोभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमञ्चधन्वनस्त्वमभयोरात्रियोर्जाम् याश्च देहस्त इषवः पराता भगवो बवा अवदत्य धनुष्वम् सहस्राक्षसिते शुधे निशील्य शय्यानाम् मुखा शिवो नः सुमना भव विज्यम् धनः कपर्दिनो विशल्यो बाणवागुम् पुता अनेसन्धस्येषव आभुरस्य निषङ्गधिः या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मानुनिष्कतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् नवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तुभिश्वतः अधो यैषुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिवाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय त्रिशीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिने